सर्वरूपे च नमः कल्याणदायिके महासम्पत्प्रदे देवी धनदायै नमोऽस्तुते महाभोगप्रदे देवी महाकामप्रपूरिते सुखमोक्षप्रदे देवी धनदायै नमोऽस्तुते ब्रह्मरूपे सदानन्दे सदानन्दस्वरूपिणी द्रुतसिद्धिप्रदे देवी धनदायै नमोऽस्तुते उद्यत्सूर्यप्रकाशाभे उद्यदादित्यमण्डले शिवतत्त्वप्रदे देवी धनदायै नमोऽस्तुते विष्णुरूपे विष्णुनुते विश्वपालनकारिणी महासत्त्वगुणिकान्ते धनदायै नमोऽस्तुते शिवरूपे शिवानन्दे कारणानन्दविग्रहे विश्वसंहाररूपे च धनदायै नमोऽस्तुते पञ्चतत्त्वस्वरूपे च पञ्चाचार सदारते साधकाभीष्टदे देवी धनदायै नमोऽस्तुते सुवर्णवृद्धिं कुरु मे गृहे श्री कल्याणवृद्धिं कुरु मे गृहे श्री विभूतिवृद्धिं कुरु मे गृहे श्री सौभाग्यवृद्धिं कुरु मे गृहे श्री श्रीशाङ्घ्रिभक्तिं हरदा सदास्यं प्रसन्नमन्त्रार्ध दृढैकनिष्ठां गुरोस्मृतिं निर्मलबोधबुद्धिं प्रदेहि मे देहि परं पदं श्रीः पृथ्वीपतित्वं पुरुषोत्तमत्वं विभूतिवासं विविधार्थसिद्धिं सम्पूर्णसिद्धिं बहुवर्षभोगान् प्रदेहि मे देहि पुनः पुनस्त्यं वागार्धसिद्धिं बहुलोकवश्यं वयस्थिरत्वं ललनासुभोगं पौत्रादिलब्धिं सकलार्थसिद्धिं प्रदेहि मे भार्गवी जन्मजन्मनि एकभुक्तोऽन्वहमेकवर्षं विशुद्धति सप्तति वारजापि अमन्दसौभाग्य परमाकटाक्षात् भवेत् सहस्राक्ष शताधिकश्रीः भवेत् सहस्राक्ष शताधिकश्रीः श्रीधनदा उवाच देवी देवमुपागम्य नीलकण्ठं मम प्रियं कृपया पार्वती प्राह शङ्करं करुणाकरम् श्रीदेव्युवाच ब्रूहि वल्लभसाधूनां दरिद्राणां कुटुम्बिनां दरिद्रदलनोपायमञ्जसैव धनप्रदम् श्रीशिव उवाच पूजयन् पार्वती वाक्यमिदमाह महेश्वरः
उचितं जगदम्बासि तव भूतानुकम्पया ससीतं सानुजं रामं साञ्जनेयं सहानुगम् प्रणम्य परमानन्दं वक्ष्येऽहं स्तोत्रमुत्तमम् धनदं श्रद्धानां सद्यः सुलभकारकम् योगक्षेमकरं सत्यं सत्यमेव वचो मम पठन्त पाठयन्तोऽपि ब्राह्मणैरास्तिकोत्तमैः धनलाभो भवेदशुनाशमेति दरिद्रता भूभवांश भवां भूत्यै भक्तिकल्पलतां शुभां प्रार्थयत्तां यथा कामं कामधेनुस्वरूपिणी धनदे धनदे देवी दानशीले दयाकरे त्वं प्रसीद महेशानि यदर्थं प्रार्थयाम्यहम् धरामरप्रिये पुण्ये धन्ये धनदपूजिते सुधनं धार्मिकं देहि यजमानाय सत्वरम् रम्ये रुद्रप्रिये रूपे रामरूपे रतिप्रिये शिखी सखमनोमूर्ते प्रसीद प्रणते मयि आरक्तचरणाम्भोजे सिद्धि सर्वार्थदायिके दिव्याम्बरधरे दिव्ये दिव्यमाल्योपशोभिते समस्तगुणसम्पन्ने सर्वलक्षणलक्षिते शरच्चन्द्रमुखे नीले नीलनीरजलोचने चञ्चरीकचमूचारु श्रीहारकुटिलालके मत्ते भगवति मातः कलकण्ठरवामृते हासावलोकनैर्दिव्यैर्भक्तचिन्तापहारिके रूपलावण्यतारुण्यकारुण्यगुणभाजने क्वणकङ्कणमञ्जीरे लसल्लीलाकराम्बुजे रुद्रप्रकाशिते तत्त्वे धर्माधारे धरालये प्रयच्छ यजमानाय धनं धर्मैकसाधनम् मातस्त्वं मे विलम्बेन दिशस्व जगदम्बिके कृपया करुरागारे प्रार्थितं कुरु मे शुभे वसुधे वसुधारूपे वसुवासववन्दिते धनदे यजमानाय वरदे वरदा भव ब्रह्मण्ये ब्राह्मणे पूज्ये पार्वती शिवशङ्करे स्तोत्रं दरिद्रता व्याधिशमनं सुधनप्रदम् श्रीकरे शङ्करे श्रीदे प्रसीद मयि किङ्करे पार्वतीशप्रसादेन सुरेश किङ्करेरितं श्रद्धया ये पठिष्यन्ति पाठयिष्यन्ति भक्तितः सहस्रमयुतं लक्षं धनलाभो भवेत् ध्रुवम् धनदाय नमस्तुभ्यं निधिपद्माधिपाय च भवन्तु त्वत्प्रसादान्मे धनधान्यादिसम्पदः इति श्रीधनलक्ष्मीस्तोत्रं सम्पूर्णम्। अस्य श्री महात्रिपुरसुन्दरी मन्त्रवर्णात्मक कवच महामन्त्रस्य दक्षिणामूर्तिर्ऋषिः अनुष्टुप् श्री महात्रिपुरसुन्दरी देवता ऐं बीजं सौः शक्तिः क्लीं कीलकं मम शरीररक्षणार्थे जपे विनियोगः बालार्कमण्डलाभासां चतुर्बाहुं त्रिलोचना
पाशाङ्कुशधनुर्बाणान् धारयन्तीं शिवं भजे। ककारः पातु मे शीर्षम् एकारः पातु फालकम् ईकारः पातु मे वक्त्रं लकारः पातु कर्णकम् ह्रीङ्कारः पातु हृदयं वाग्भवश्च सदावतु हकारः पातु जठरं सकारो नाभिदेशकम् ककारो व्याद्वस्तिभागं हकारः पातु लिङ्गकम् लकारो जानुनी पातु ह्रीङ्कारो जङ्घयुग्मकम् कामराजः सदा पातु जठरादिप्रदेशकम् सकारः पातु मे जङ्घे ककारः पातु पृष्ठकम् लकारो व्यान्नितम्बं मे ह्रीङ्कारः पातु मूलकम् शक्तिबीजः सदा पातु मूलाधारादिदेशकम् त्रिपुरा देवता पातु त्रिपुरेशी च सर्वदा त्रिपुरा सुन्दरी पातु त्रिपुरा श्रीस्तथावतु त्रिपुरा मालिनी पातु त्रिपुरा सिद्धिदावतु त्रिपुराम्बा तथा पातु पातु त्रिपुरभैरवी अणिमाद्यास्तथा पातु ब्राह्म्याद्या पातु मां सदा दशमुद्रास्तथा पातु कामाकर्षणपूर्वकाः पातु मां षोडशदले यन्त्रेणङ्गकुमारिका पातु मां पृष्ठपत्रे तु सर्वसंक्षोभणादिका पातु मां दशकोणे तु सर्वसिद्धिप्रदायिका पातु मां ब्राह्यदिक्कोणे मध्यदिक्कोणके तथा सर्वज्ञाद्यास्तथा पातु सर्वाभीष्टप्रदायिका वशिन्याद्यास्तथा पातु वसुपत्रस्य देवता त्रिकोणस्यान्तराळे तु पातु मामायुधानि च कामेश्वर्यादिका पातु त्रिकोणे कोणसंस्थिता बिन्दुचक्रे तथा पातु महात्रिपुरसुन्दरी इतीदं कवचं देवि कवचं मन्त्रसूचकम् यस्मै कस्मै न दातव्यं न प्रकाश्यं कथं च न यस्त्रिसन्ध्यं पठेद्देवी लक्ष्मीस्तस्य प्रजायते अष्टम्यां च चतुर्दश्यां यः पठेत् प्रयतः सदा प्रसन्ना सुन्दरी तस्य सर्वसिद्धिप्रदायिनी इति श्रीरुद्रयामले तन्त्रे त्रिपुरा हृदये कवचरहस्यं सम्पूर्णम्। महामाया महालक्ष्मी महावाणी महेश्वरी महादेवी महारात्रि महिषासुरमर्दिनी कालरात्रि कुहुः पूर्णा नंदा भद्रिका निशा जया रिक्ता महाशक्ति देवमाता कृशोदरी शचीन्द्राणी शुक्रनुता शङ्करप्रियवल्लभा महावराह जननी मदनोन्मधिनी तारा वैकुण्ठनाथरमणी विष्णुवक्षस्थलस्थिता विश्वेश्वरी विश्वमाता वरदा शिवा शूलिनी चक्रिणी पासिनी शङ्खधारिणी गदिनी मुण्डमाला कमला करुणालया पद्माक्षधारिणी महाविष्णुप्रियङ्करी गोलोकनाथरमणी गोलोकेश्वरपूजिता तारिणी
గంగా యమునా గోమతి గరుడాసన నర్మదా సరాయుస్త కావేరీ కిశోరీ సంతాపహారిణి సర్వకామప్రద మాతంగి పయస్విని కేశవనుత మహేంద్ర పరివందిత బ్రహ్మాదిదేవత నిర్మాణకారిణి దేవపూజిత కోటి బ్రహ్మాండ మధ్యస్థ కోటి బ్రహ్మాండకారిణి శృతిరూపా శృతికరీ శృతిస్మృతిపరాయణ ఇందిరా సింధుతనయ కేదారస్థలవాసిని లోకమాతృకా త్రిలోకజనని తంత్రమంత్రస్వరూపిణి తరుణి తమోహంత్రి మంగళాయతన మధుకైటభమర్దిని శుంభాసుర నివాసిని నిశుంభాదిహర మాతా హరిశంకర పూజిత సర్వదేవమయీ సర్వా శరణాగత పాలిని శరణ్యా శుంభవనిత సింధుతీర నివాసిని గంధర్వగాన రసిక గీతా గోవిందవల్లభ త్రైలోక్యపాలిని తత్వరూపా తారుణ్యపూరిత చంద్రవల్లి సర్వార్థసాధిని చంద్రముఖి చంద్రికా చంద్రపూజిత చంద్ర శశాంక భగిని గీతావాద్యపరాయణ సృష్టిరూప సృష్టికరీ సంహారకారిణి సృష్టి సుఖ సౌభాగ్య సిద్ధిదా ధనేశ్వరి వాగేశ్వరి సర్వానంద इति श्री महालक्ष्मी अष्टोत्तर रूपनामावली संपूर्णम्। चक्राकारं महातेजः तन्मध्ये परमेश्वरी जगन्माता जीवदात्री नारायणी परमेश्वरी व्यूहतेजोमयी ब्रह्मानन्दिनी हरिसुन्दरी पाशाङ्कुशेक्षुकोदण्ड पद्ममालालसत्करा दृष्ट्वा त्वां मुहुर्देवाः प्रणेमुर्विगतज्वराः तुष्टुः श्रीमहालक्ष्मीं ललितां वैष्णवीं पराम्। जयलक्ष्मी जगन्मातः जयलक्ष्मी परात्परे जय कल्याणनिलये जय सर्वकलात्मिके जय ब्राह्मी महालक्ष्मी ब्रह्मात्मिके परात्मिके जय नारायणि शान्ते जय श्री ललिते रमे जय श्री विजये देवीश्वरी श्रीदे जयर्धिदे नमः सहस्रशीर्षायै सहस्राननलोचने नमः सहस्रहस्ताब्ज पादपङ्कजशोभिते अणोरणुतरे लक्ष्मी महतोऽपि महीयसी अतलं ते स्मृतौ पादौ वितलं जानुनी तव रसातलं कटिस्ते च कुक्षिस्ते पृथिवीमता हृदयं भुवः स्वस्तेस्तु मुखं सत्यं शिरोमतौ
दृश्यचन्द्रार्कदहनादिशः कर्णाभुजः सुराः मरुत्तस्तुतवोच्छ्वास वाचस्ते श्रुतयो मताः क्रीडाते लोकरचना सखाते परमेश्वरः आहारस्ते सदानन्दो वासस्ते हृदयो हरेः दृश्यादृश्यस्वरूपाणि रूपाणि भुवनानि ते शिरोरुहाघनास्ते वै तारकाः कुसुमानि ते धर्माद्या बाहवस्ते च कालाद्या हेतयस्तव यमाश्च नियमाश्चापि करपादनखास्तव स्तनौ स्वः स्वधा कानौ सर्वजीवनदुग्धदौ प्राणायामस्तव श्वासो रसनाते सरस्वती महीरुहास्तेद्गुरुहा प्रभातं वसनं तव आदौ दया धर्मपत्नी ससर्ज निखिला प्रजाः हृष्टात्वं व्यापिनी लक्ष्मीः मोहिनी त्वं तथा परा इदानीं दृश्यसे ब्राह्मी नारायणी प्रियशङ्करी नमस्तस्यै महालक्ष्म्यै गजमुख्यै नमो नमः सर्वशक्त्यै सर्वधात्र्यै महालक्ष्म्यै नमो नमः व्याससर्ज विराजं च ततोऽयं विष्णुमीश्वरं रुदं तथा सुराग्रयाश्च तस्मै लक्ष्म्यै नमो नमः त्रिगुणायै निर्गुणायै हरिण्यै ते नमो नमः यन्त्रतन्त्रात्मिकायै ते जगन्मात्रे नमो नमः वाग्विभूत्यै गुरुतन्यै महालक्ष्म्यै नमो नमः कंभरायै सर्वविद्याभरायै ते नमो नमः जया ललिता पाञ्चाली रमातन्वै नमो नमः पद्मावती रमाहंसी सुगुणाज्ञाश्रियै नमः नमस्तुता प्रसन्नै वञ्चन्दयामास सौधरैः स्तावकामे भविष्यन्ति श्रीयसो धर्मसंभृताः विद्या विनयसम्पन्ना निरोगा दीर्घजीविनः पुत्रमित्रकलत्राढ्या भविष्यन्ति सुसम्पदः पठनाश्रवणादस्य शत्रुभीतिर्विनश्यति राजभीतिः कदनानि विनश्यन्ति न संशयः मुक्तिं मुक्तिं भाग्यवृद्धि मुत्तमां च लभे नरः श्रीलक्ष्मीनारायणसंहितायां देवसङ्घकृता श्रीमहालक्ष्मीललितास्तोत्रं सम्पूर्णम्। क्षमस्य भगवत्यम्ब
क्षमाशीले परात्परे शुद्धसत्त्वस्वरूपे च कोपादिपरिवर्जिते उपमे सर्वसाध्वीनां देवीनां देवपूजिते त्वया विना जगत्सर्वं मृततुल्यं च निष्फलम् सर्वसम्पत्स्वरूपत्वं सर्वेषां सर्वरूपिणी राजराजेश्वर्यधिदेवत्वं त्वत्कला सर्वयोषिता कैलासे पार्वती त्वं च क्षीरोदे सिन्धुकन्यका स्वर्गे च महालक्ष्मीस्त्वं मर्त्यलक्ष्मीश्च भूतले वैकुण्ठे च महालक्ष्मी देवदेवी सरस्वती गङ्गा च तुलसीत्वं च सावित्री ब्रह्मलोकतः कृष्णप्राणाधिदेवी त्वं गोकुले राधिका स्वयं रासे रासेश्वरी त्वं च बृन्दावने वने कृष्णप्रिया त्वं भाण्डीरे चान्द्रचन्दनकानने विराजा चम्पकवने शत्रुशृङ्गे च सुन्दरी पद्मावती पद्मवने मालती मालतीवने कुन्ददन्ती कुन्दवने सुशीला केतकीवने कदम्बमाला त्वां देवी कदम्बकाननेऽपि च राजलक्ष्मी राजगेहे गृहलक्ष्मीर्गृहे गृहे युत्युक्तां देवता सर्वाः मुनयो मनवस्तदा रुरुदुर्नम्रवदना शुष्ककण्ठोष्टतालुकाः इति लक्ष्मीस्तवं पुण्यं सर्वदेवैकृतं शुभं यः पठेत् प्रातरुद्धाय स वै सर्वं लभेत् ध्रुवम् अभार्यो लभते भार्यं विनीतां सुसुतां सतीं सुशीलां सुन्दरीं रम्या मतिसुप्रियवादिनीं पुत्रपौत्रवतीं शुद्धां कुलजां कोमलां वराम् अपुत्रो लभते पुत्रं वैष्णवं चिरं जीविनं परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनीं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टस्त्रीर्लभते श्रियं हतबन्धुर्लभते बन्धुं धनभ्रष्टो धनं च लभेत् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठा च लभेत् ध्रुवम् सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं हर्षानन्दकरं शश्वा धर्ममोक्षसुहृत्प्रदं धर्ममोक्षसुहृत्प्रदम्